सर्वेभ्यो विश्व संस्कृत दिनस्य संस्कृत सप्ताहस्य च हार्दाः शुभकामनाः। संस्कृत भाषा इयं ज्ञान भाषा अस्ति, किन्तु बहु कठिना नास्ति। स्वल्पेन प्रयत्नेन संस्कृतेन संभाषणं कर्तुं शक्नुमः। संस्कृतम् अस्माकम् अभिमानस्य विषयः। संस्कृतेन भारतस्य एकात्मता रक्षिता भवति। एवमेव अस्माकं परम्पराम् अवगन्तुं संस्कृतम् अनिवार्यमस्ति। मेधाशक्तिः स्मरणशक्तिश्च संस्कृतेन वर्धते। अतएव सर्वेपि संस्कृतस्य अध्ययनम् अवश्यं कुर्वन्तु इति आशास्महे। अधुना तु पठनार्थं बहवः उपायाः सन्ति। तेषाम् उपयोगः क्रियते चेत् महान् लाभः भविष्यति। वदतु संस्कृतं, जयतु भारतं, जयतु संस्कृतं विश्वपोषकम्।